श्रीमन्नारायणीयं दशकं 95 ध्यानयोगः ध्यानयोगम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। आदौ हैरण्यगर्भितनुमविकल जीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने। तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हि त्वमेव। सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोष्येषु प्रवृत्तिः सतमसि रजसि प्रोदते दुर्निवारा। चित्तं तावद्गुणाशग्रथितमिहमितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येक भक्तिः शरणमिति भवान् हंसरूपी न्यगादीत्। सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः। त्वञ्च चख्यात सख्येननुमहिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युताशस्य चाशाखा सर्वा स्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः। सोऽयं कल्विन्द्रिलोकं कमलजभवनं योगसिद्धिं शहृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः। सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चं त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदक्वेन्द्रियाणां। चित्ताद्रिभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः। त्वद्गाता स्वादसिद्धाञ्जन सततमरे मृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या। ध्यानन्ते शीलयेयं समतनुसुख बद्धासनो नासिकाग्र न्यस्ताक्षः पूरकाद्ये जितपवनपतश्चित्त पद्मं त्ववाञ्चम्। ऊर्ध्वाग्रं भावयित्वा रविविदुषिकिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम्। आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहास स्यन्दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम्। श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचैलं चारुस्निग्धोरुमम्बोरुकललितपदं भावयेकं भवन्तम्। सर्वाङ्गीष्वङ्गरङ्गत्कुतुकमिति मुहुर्धारयन्नीश चित्तं तत्राप्येकत्र युञ्जे वदन सरसिजे सुन्दरे मन्दकासे। तत्रालीनन्तु चेतः परमसुख चिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम्। इत्थं त्वद्ध्यानयोगे सति पुनरणिमाद्यष्ट संसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे। त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेकं त्वामेवानन्दपूर्णं पवनपुरपति पाहि मां सर्वतापात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।